नमस्तस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो या नमः। देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो या नमः। देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो या नमः। देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमो नमः। स्तुतासुरैः पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः। देव्या गणेशतैस्तत्र कृतं युद्धं महासुरैः यथेषां तुष्टवृद्देवा पुष्पवृष्टिमुजो दिवि। बोलो जगदम्बा माता की जय, मांदा माता की जय। ज्ञानिनामपि चेतांसि देवी भगवती सा पदादाक्षिणाय महाराजा प्रयच्छति दुर्गे।